नमस्कारः। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। न हि सुप्तस्य सिंहस्य प्रविशन्ति मृगे मृगाः। अर्थात उद्यमेन हि सिद्ध्यन्ति नाम यः पुरुषः उद्यमं करोति तस्य एव कार्याणि सिद्धयन्ति। कार्याणि न मनोरथैः नाम केवलं चिन्तनमात्रेण वा इच्छामात्रेण कार्यसिद्धिः न भवति। न हि सुप्तस्य सिंहस्य यदा निद्रायां सिंहस्य मुखे मृगाः स्वयमेव न प्रविशन्ति मृगे मृगाः। यदा आलस्यं त्यक्त्वा प्रयत्नः कुर्वतः एव फलसिद्धिः भवति। ధన్యవాదాः।